चतुर्विंशः सर्गः ततः प्रभाते विमले कृताह्निकमरिन्दमो विश्वामित्रं पुरस्कृत्य नद्यास्थिरमुपागतौ ते च सर्वे महात्मानो मुणयः संशितव्रताः प्यशुभां नावं विश्वामित्रमथाब्रुवन् आरोहतो भवान् राजपुत्र राजपुत्रपुरस्कृतः अरिष्टं गच्छ पन्थानं मा भूत्कालस्य पर्ययः विश्वामित्रस्तथेत्युक्त्वा तान्दृषेन् च ततारसहितस्ताभ्यां सरितं सागरङ्गमाम् तत्र शुश्राववै शब्दं तोयसंरम्भवर्धितं मध्यमागम्यतो यस्य तस्य शब्दस्य निश्चयम् ज्ञातुकामो महातेजाः सह रामक्कनीयसा अहरामक्सरिन्मध्ये पप्रच्छ मुनिपुङ्गवम् वारिणो भिद्यमानस्य किमयं तु मूलोध्वनिः राघवस्य वचः श्रुत्वा कौतूहलसमन्वितम् कथयामास धर्मात्मा तस्य शब्दस्य कैलास कैलासपर्वते राम मनसा निर्मितं परम् ब्रह्मणा तेनेदं मानसं सरह तस्मात् शुश्रावसरसः योध्यामुपगूहते सरप्रवृत्ता सरयूः पुण्या ब्रह्म सरश्च्युता तस्यायमतोलः शब्दो वारिसंक्षो भजो प्रणामं नियतः कुरु ताभ्यां तु तावुभौ कृत्वा तेरं तीरं दक्षिणमासाद्य जग्मतो लघुविक्रमो सवनं घोरसङ्काशं दृष्ट्वा नरवरात्मजः अविप्रहतमैक्ष्वाकः पप् प्रचनिपुङ्गवम् अहो वनमिदं दुर्गं झिल्लिका गणसंयुतं भैरवैश्वापदैकीर्णं शकुन्तैर्दारुणारवैः नानाप्रकारैशकुनैर्वाच्यद्भिर्भैरवस्वणैः सिंहव्याघ्रवराहैश्च वारणैश्चापी शोभितम् द्वाश्वकर्णककुभैर्भिल्वतीन्दुकपाटलैः सङ्कीर्णम् बदरीभिश्च किम् दारुणं दारुणम् वणम् तमुवाच महाते विश्वामित्रो महामुनिः श्रूयताम् वत्स कुत्स्थ यस्यैतद्दारुणं वणम् एतौ जनपदौ स्वीतो पूर्वमास्तां नरोत्तम नरोत्तम मलदाश्च करुषाश्च देवनिर्माणनिर्मितो पुरा वृत्रवधेरामलेन समभिप्लुतम् क्षुधा चैव सहस्राक्षं ब्रह्महत्या समाविशत् तमिन्द्रं मलिनं ऋषयश्च तपोधनाः कलशै स्नापयामासोर्मलं चास्य प्रमोचयन् इह भूम्यां मलं दत्वा देवाकारुषमेव च शरीरजं महेन्द्रस्य ततो हर्षं प्रपेदिरें निर्मलो निष्करोषश्च शुद्ध इन्द्रो यथा भवत् ततो देशस्य सुप्रीतो वरं प्रादादनुत्तमम् इमौ जनपदौ स्पीतो ख्यातिं लोके गमिष्यतः मलदाश्च करुषाश्च ममाङ्गमलधारिणो साधु देवाः पाकाशासनमब्रुवन् देशस्य पूजां तां दृष्ट्वा कृतां शक्रेण एतो एतौ जनपदौ स्पीतो दीर्घकालमरिन्दमलदाश्च करुषाश्च मुदिता धनधान्यतः कस्यचित् तकालस्य यक्षिणी कामरूपिणी बलं नागसहस्रस्य धारयन्ति तदा ह्यभूत् भद्रं ते सुन्दस्य धीमतः मारीचो राक्षसपुत्रो तस्या शक्रपराक्रमः वृत् विपुलास्यत विपुलास्यतनुर्महान् राक्षसो भैरवाकारो नित्यं त्रासयते प्रजाः इमौ जनपदौ नित्यं विनाशयति राघव मलदांश्च करुशांश्च ताटका सेयं सेयम् पन्तानमावृत्य वसत्यत्यर्धयोजने अत एव च गन्तव्यम् ताटकायावनम् यतः स्वबाहुबलमाश्रित्य जहि माम् दुष्टचारिणी मन्योगदिमं देशं कुरो निष्कण्टकं पुनः न हि कश्चिदिमं देशं शक्तो ह्या यक्षिण्या घोरया राम उत्सादितमसह्यया एतत् ते सर्वमाख्यातम् यतैतद्दारुणं वनम् यक्षाच्योत्सादितम् सर्वम् अद्यापि न निवर्तते इत्यार्षे श्रीमद् रामायणे वाल्मीकियादिकाव्ये बालकाण्डे चतुर्विंशः सर्गः